इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः गणेश हेगडे। आदौ मुख्यवार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी प्रथमवारं प्राप्ताधिकारमतदातॄन् अभ्यर्थितवान् यत् ते आगामिषु लोकसभानिर्वाचनेषु अत्यधिकसंख्यायां मताधिकारस्य प्रयोगं कुर्युः। भारतस्य महिलाशक्तिः प्रत्येकस्मिन् क्षेत्रे प्रगतेः नूतनशिखरं स्पृशति इति प्रधानमन्त्री श्री नरेन्द्र मोदी आकाशवाण्याः मन की बात कार्यक्रमे प्रतिपादितवान्। अपि च वन्यजीवसंरक्षणविषये डिजिटल् नवाचारस्य महत्त्वं विशदीकृतवान्। श्री मोदी सामग्रीनिर्मातॄणां प्रतिभायाः सम्मानार्थं राष्ट्रियनिर्मातृपुरस्कारस्य आरम्भं कृतवान्। लोकसभानिर्वाचनकारणेन राजनैतिकशिष्टाचारं विलक्ष्य आगामि मासत्रयं यावत् मन की बात कार्यक्रमस्य प्रसारणं न भविष्यति। प्रधानमन्त्रिणा श्रीमोदिना गुजरातराज्ये देशस्य दीर्घतम केबल सेतोः सुदर्शन सेतु इत्यस्य उद्घाटनं विहितम्। बहुजन समाजवादी पार्टीति दलस्य सांसदः रितेश पाण्डेयः अद्य भाजपायां सम्मिलितः। अपि च पुरुषाणां FIH हाकी प्रो लीग् इत्यस्मिन् अद्य ओडिशायाः रौरकेलायां भारत आयर्लैण्ड् देशयोः समूहयोः मध्ये प्रतिद्वन्द्वं भविष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री श्री नरेन्द्र मोदी प्रथमवारं प्राप्तमताधिकारान् 18+ युवमतदातॄन् आगामिषु लोकसभानिर्वाचनेषु अत्यधिकसंख्यायां मताधिकारस्य प्रयोगं कर्तुम् आग्रहं कृतवान्। अद्य प्रातः आकाशवाण्याः मन की बात कार्यक्रमे राष्ट्रं सम्बोधयन् श्रीमोदिना भणितं यत् निर्वाचनप्रक्रियायां यथा यथा अधिकं युवानः भागं गृह्णन्ति तथा तथा तस्य परिणामाः देशस्य कृते अधिकलाभप्रदाः भविष्यन्ति। श्रीमोदी प्रसन्नतां प्राकटयत् यत् निर्वाचन आयोगेन मेरा पहला वोट देश के लिए इति अभियानं प्रारब्धम्। एतेन माध्यमेन प्रथमवारं मतदातारः अधिकतमसंख्यायां मतदानं कर्तुं प्रार्थिताः सन्ति। प्रधानमन्त्री उक्तवान् यत् लोकसभानिर्वाचनस्य वातावरणं देशे सर्वत्र व्याप्तम् अस्ति। सः मार्च मासे आचारसंहितायां प्रवर्तनस्य सम्भावनायाः विषये अवदत्। सः प्रकाशितवान् यत् मन की बात इत्यस्य कार्यक्रमस्य विगत दशोत्तरशत संस्करणेषु अपि देशस्य सामूहिकशक्तेः उल्लेखः एव अभवत् तथा च सैव अस्य कार्यक्रमस्य महती सफलता अपि वर्तते। सः सूचितवान् यत् लोकसभानिर्वाचनं दृष्ट्वा राजनैतिकशिष्टाचारस्य पालनेन मन की बात इत्यस्य प्रसारणम् आगामि मासत्रयं यावत् न भविष्यति। अन्ताराष्ट्रिय महिला दिवसः मार्च मासस्य 8मे दिनाङ्के आचर्यते। प्रधानमन्त्रिणा मोदिना उक्तं यत् एषः विशेषदिवसः देशस्य विकासयात्रायां महिलाशक्तेः योगदानाय प्रणामसमर्पणस्य अवसरः अस्ति। महाकवि भर्तियारस्य उक्तिम् उद्धृत्य सः अवदत् यत् यदा महिलाः समानावकाशान् प्राप्नुयुः तदा एव जगतः समृद्धिः भविष्यति। भारतस्य महिलाशक्तिः प्रत्येकस्मिन् क्षेत्रे प्रगतेः नूतनशिखरं स्पृशति इति मोदी प्रतिपादितवान्। सः अवदत् यत् नमो ड्रोन दीदी अद्यत्वे चर्चायाम् अस्ति। अद्यतन मन की बात इत्यस्मिन् कार्यक्रमे प्रधानमन्त्री उत्तरप्रदेशस्य सीतापुरस्य नमो ड्रोन दीदी सुनीतया सह भाषितवान्। मोदी तस्याः अभिनन्दनं कृत्वा अवलोकितवान् यत् नमो ड्रोन दीदी देशे कृषेः आधुनिकीकरणस्य महत् साधनं भवति। अस्मिन् समये श्रीमोदी प्राकृतिककृषिक्षेत्रस्यापि उल्लेखं कृतवान् यत्र महिलाः स्वनेतृत्वक्षमतायाः परिचयं कारितवत्यः। प्रधानमन्त्री जलजीवन मिशन जलसंरक्षणविषयेषु अपि महिलानां भूमिकायाः प्रशंसां कृतवान्। अस्मिन्नवसरे श्रीमोदिना वन्यजीवसंरक्षणस्य विषये अपि विशदीकृतम्। मार्च मासस्य तृतीये दिने विश्व वन्यजीवदिवसः आचर्यते। वन्यजन्तुसंरक्षणविषये जागरूकतां प्रसारयितुम् अयं दिवसः आचर्यते। श्रीमोदी अवदत् यत् अस्मिन् वर्षे विश्व वन्यजीवदिवसस्य विषये डिजिटल् नवाचारः सर्वोपरि स्थापितः अस्ति। सः प्रसन्नतां प्रकटितवान् यत् देशस्य विभिन्नेषु भागेषु वन्यजीवसंरक्षणार्थं प्रौद्योगिक्याः व्यापकरूपेण उपयोगः क्रियते। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते।
सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूस् ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्रिणा अद्य प्रातः मन की बात इत्यस्मिन् कार्यक्रमे उक्तं यत् सर्वकारस्य प्रयत्नेन विगतेषु वर्षेषु व्याघ्राणां संख्या वर्धिता अस्ति। महाराष्ट्रस्य चन्द्रपुरस्य व्याघ्रसंरक्षणक्षेत्रे व्याघ्राणां संख्या 250 अभवत्। मोदिना उक्तं यत् चन्द्रपुरमण्डले मनुष्याणां व्याघ्राणां च मध्ये द्वन्द्वं न्यूनीकर्तुं कृत्रिमबुद्धेः साहाय्यं स्वीक्रियते। ग्रामाणां वने च सीमायां कैमरा यन्त्राणि स्थापितानि सन्ति। यदा कदापि कृत्रिमबुद्धिमत्ता AI इत्यस्य साहाय्येन कस्यचित् ग्रामस्य समीपं व्याघ्रः आगच्छति तदा स्थानीयजनाः स्वस्य दूरभाषयन्त्रे मोबाइल अलर्ट प्राप्नुवन्ति। प्रधानमन्त्रिणा अस्य व्याघ्रसंरक्षणकेन्द्रं परितः 13 ग्रामेषु जनानां कृते बहुसुविधां प्रदानाय एतस्याः व्यवस्थायाः प्रशंसा कृता। श्री मोदी घोषितवान् यत् देशे सामग्रीनिर्मातॄणां प्रतिभायाः सम्मानार्थं राष्ट्रियनिर्मातृपुरस्कारस्य आरम्भः कृतः। सः अवदत् यत् सामाजिकपरिवर्तनस्य प्रभावी स्वराः भवितुं प्रौद्योगिक्याः उपयोगं कुर्वतां विभिन्नवर्गेषु परिवर्तनकारिणां सम्मानार्थं सज्जता क्रियते। स्पर्धा MyGov इत्यत्र प्रचलति। मोदी सामग्रीनिर्मातृभ्यः आग्रहं कृतवान् यत् ते प्रतियोगितायां सम्मिलिताः भवेयुः तथा च जनाः स्वप्रियसामग्रीनिर्मातॄणां राष्ट्रियनिर्मातृपुरस्काराय नामाङ्कनं च कुर्युः। प्रधानमन्त्री नरेन्द्र मोदी अद्य गुजरातस्य देवभूमि द्वारकामण्डले बेट् द्वारकाद्वीपं मुख्यभूमि ओखां च संयोजयतः अरबसागरोपरि 2.32 किलोमीटर परिमितस्य देशस्य दीर्घतमस्य केबल सेतोः सुदर्शन सेतु इत्यस्य उद्घाटनं कृतवान्। सेतुरेषः प्रायः 950 कोटिरूप्यकाणां व्यये निर्मास्यते। श्री मोदी अद्य बेट् द्वारकास्थे भगवान् श्रीकृष्णमन्दिरे पूजाप्रार्थनां कृत्वा स्वदिनस्य आरम्भं कृतवान्। प्रधानमन्त्री राजकोटनगरे सार्वजनिकसमारोहे 5 नूतन अखिल भारतीय चिकित्सा विज्ञान संस्थान परिसराणाम् उद्घाटनं करिष्यति। एतानि 5 चिकित्सासंस्थानानि गुजरातस्य राजकोटे, पञ्जाबस्य बठिण्डायाम्, उत्तरप्रदेशस्य रायबरेल्यां, पश्चिमबङ्गस्य कल्याण्याम्, आन्ध्रप्रदेशस्य मंगलगिरौ च स्थितानि सन्ति। बहुजन समाजवादी पार्टीतिदलस्य सांसदः रितेश पाण्डेयः अद्य दिल्लीनगरे उत्तरप्रदेशस्य उपमुख्यमन्त्रिणः ब्रजेशपाठकस्य अन्येषां भाजपानेतॄणां च उपस्थितौ भाजपादले सम्मिलितः। पूर्वमद्य रितेशपाण्डेयः बसपादलाय त्यागपत्रं दत्तवान्। सः उत्तरप्रदेशस्य अम्बेडकर नगरात् लोकसभासांसदः आसीत्। विदेशमन्त्री एस जयशंकरः प्रतिपादितवान् यत् भारत, ऑस्ट्रेलिया, जापान, अमेरिकाभ्यः समाविष्टः क्वाड समूहः चतुर्णां बृहत् जीवन्तप्रजातन्त्ॄणां कृते महत्वपूर्णं सारभूतं च मञ्चम् अभवत् यद्धि मुक्तसमावेशीय भारत-प्रशान्तक्षेत्रस्य धारणायै प्रतिबद्धः अस्ति। नवदिल्लीनगरे क्वाड थिंक टैंक मञ्चं सम्बोधयता जयशंकरेण उक्तं यत् एषः चतुर्राष्ट्रसमूहः वैश्विकहिताय वैश्विकसामान्यस्य च कृते अस्ति। सः अवदत् क्वाड इत्यस्य वृद्धिः तीव्रगत्या अभवत् यतोहि 4 अपि सर्वकाराः एतदर्थम् असामान्यकार्याणि कृतवन्तः। शिक्षामन्त्रालयेन सर्वाणि राज्याणि केन्द्रशासितक्षेत्राणि च पत्रमुखेन अनुरोधितानि यत् तानि ऐषमः सत्रादारभ्य प्रथमश्रेण्यां प्रवेशस्य आयुः 6 वर्षाणि भवति इति सुनिश्चितीकुर्युः। अवधेयमस्ति यदेतत् राष्ट्रियशिक्षानीतिः 2020 तथा बालानां निःशुल्क अनिवार्यशिक्षा अधिनियमस्य प्रावधानानाम् अनुसारम् अस्ति। पुरुषाणां FIH हॉकी प्रो लीग इत्यस्मिन् अद्य ओडिशायाः रौरकेला नगरस्य बिर्सामुण्डा हॉकी क्रीडाङ्गणे भारत आयरलैंड देशयोः समूहयोः मध्ये प्रतिद्वन्द्वं भविष्यति। सायं 7:30 इयं स्पर्धा आरप्स्यते इति वार्ताः।